अत्यागुं शूद्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद् वायुश्च प्राणश्च मुखात् अग्निरजायत नाभ्या आसीरन्तरिक्षगुं शेषोऽदौ समवर्तत प्रज्ञामो निर्दिशः श्रोत्रान् तथा लोकान् अकल्पयन् यत्पुरुषेण हविषा देवा जन्मपदन्वत वसन्तो स्यासीदाज्यं वेद्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः वेदाः देवादजनन्दन्वाना अवनन् पुरुषं पशुं गण्येन देवास्तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानः सजन्त यत्र पूर्वे कार्याः सन्ति देवाः अभ्यः संवेदः पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाविदधद्रूपमेति तन्मर्तस्य देवत्वमा